ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धीपरिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे अंतरंगादपि अपवादौ बलवान् येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति द्वे परिभाषे आश्रित्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। अपवादस्वरूपविमर्शः, अपवादपदस्य प्राबल्ये हेतुः, अपवादस्य बाधकत्वे किं बीजं, विषयभेदे अपवादत्वं वर्तते न वा, अत्र कैयटाशयवर्णनम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वेषु पाठेषु परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति एका परिभाषा आगता। परशास्त्रापेक्षया नित्यशास्त्रस्य प्राबल्यं, पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं, नित्यशास्त्रापेक्षया अंतरंगशास्त्रस्य प्राबल्यं, अंतरंगशास्त्रापेक्षया अपवादशास्त्रस्य प्राबल्यं च बोधितम्। तत्र पूर्वपरयोः विषये इदं पूर्वशास्त्रम् इदं परशास्त्रम् इति अष्टाध्याय्याः क्रमेण ज्ञातुं शक्यते। परनित्ययोः नित्यविषये कृताकृतप्रसंगित्वं नित्यत्वम् इति नित्यशास्त्रस्य प्राबल्ये कारणं प्रतिपादितम्। तदनन्तरं नित्यशास्त्रापेक्षया अंतरंगशास्त्रस्य प्राबल्यं बोधितम्। अंतरंगे कर्तव्ये बहिरंगस्य असिद्धत्वात् इति। एवं रीत्या पूर्व पर नित्य अंतरंगाः अंतरंगपदार्थाः कथं सन्ति इति ज्ञानम् अस्माकम् अस्ति। अंतरंगापेक्षया अपवादशास्त्रस्य प्राबल्यं तयैव परिभाषया बोध्यते। परन्तु अपवादः कः, कीदृशं शास्त्रम् अपवादशास्त्रं भवति इति एतावत्पर्यन्तं नोक्तम्। इदानीम् अपवादः एतादृशं शास्त्रं चेत् अपवादशास्त्रं भवति इति इतः परम् अस्मिन् पाठे उच्यते। अतः प्रकृते अत्र परिभाषा एवमस्ति। अंतरंगादपि अपवादो बलवान्, अंतरंगशास्त्रादपि अपवादशास्त्रं प्रबलं भवति इति अपवादस्य प्राबल्यं प्रथमतः अस्मिन् पाठे प्रथमा या परिभाषा अस्ति तया परिभाषया बोध्यते। अंतरंगादपि अपवादः बलवान् इति। तत्र मूलकारेण नागेशभट्टेन तदनन्तरम् उक्तं तत्र अपवादपदार्थमाः इति। अपवादस्य स्वरूपं कथं भवति इति विषये परिभाषा द्वितीया अत्र आरब्धा अस्ति। येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति परिभाषायाः स्वरूपम् अस्ति। अत्र परिभाषायाम् अंशद्वयमस्ति। येन नाप्राप्ते यो विधिरारभ्यते सः इति एकः अंशः, तस्य बाधकः भवति द्वितीयः अंशः वर्तते। तत्र प्रथमेन अंशेन अपवादस्वरूपं बोध्यते। येन नाप्राप्ते यो विधिरारभ्यते सः इत्यंशेन अपवादस्वरूपं बोध्यते। तदनन्तरं तस्य बाधको भवति इति द्वितीयेन अंशेन बाधकत्वं लोकसिद्धं अनया परिभाषया अनूद्यते। लोकसिद्धं बाधकत्वं किम्
इति तु अग्रे आगच्छति। तद्विषये तदानीं स्पष्टतया वयं विचारं कुर्मः। एवं रीत्या अत्र द्वाभ्याम् अंशाभ्याम् अत्र परिभाषा युक्ता अस्ति। तया परिभाषा तस्याः परिभाषायाः विषये इदानीं वयं परिशीलयामः अग्रे। येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति परिभाषायाः स्वरूपमस्ति। अत्र येन नाप्राप्ते यः विधिः आरभ्यते सः तस्य बाधकः भवति। एवं रीत्या अत्र पदानि सन्ति। अत्र परिभाषा घटकानि पदानि कथं निष्पन्नानि इति किञ्चित् इदानीं परिशीलयामः। प्राप्तः इत्यत्र प्र इत्युपसर्गपूर्वक आप्लुव्याप्तौ इति धातोः नपुंसके भावेक्तः इति सूत्रेण भावार्थे तप्रत्ययः विहितः। भावः नाम कः इति चेत् भावः नाम धात्वर्थः। नाप्राप्तः इत्यस्ति। नाप्राप्तः इत्यत्र नैद्वयमस्ति। न प्राप्तः न अप्राप्तः नाप्राप्तः इति। अप्राप्तः इत्यत्र न प्राप्तः अप्राप्तः इति नैसमासः, नैतत्पुरुषसमासः। न अप्राप्तः नाप्राप्तः इति। न अप्राप्तः इत्यत्र अत्र शुप् सहसुपा इति सूत्रेण समासः। अतः अत्र समासः नैसमासो न। यदि नैसमासश्चेत् तदानीं नलोपो नयः इति सूत्रेण यथा अनश्वः इत्यादिस्थलेषु न अश्वः अनश्वः न सत्यम् असत्यम् इत्यादिस्थलेषु यथा नयः लोपः कृतः तथा अत्र नयः लोपः आगच्छेत्। परन्तु अयं च समासः न नैसमासः, सहसुपा इति सूत्रेण समासः। अतः अत्र नयः लोपः न भवति। तत्र भाष्यकारेणैव उक्तं पुरुषोदरादित्वात् अत्र नकारस्य लोपः न भवति इति। तदनन्तरं येन इत्यत्र तृतीया अस्ति। येन इति तृतीया कस्मिन् अर्थे इति किञ्चित् विचारणीयम्। अत्र येन नाप्राप्तः इत्यत्र भावे क्तप्रत्ययः कृतः खलु। भावे क्तप्रत्ययेन कर्ता नोक्तः। अतः अनुक्ते कर्तरि कर्तृकरणयोस्तृतीया इत्यनेन तृतीया विभक्तिः कर्तरि भवति। एवञ्च परिभाषार्थः एवं भवति यत्कर्तृक इति। तदनन्तरं नाप्राप्त इत्यत्र नैद्वयमस्ति इति पूर्वमुक्तमेव खलु। तत्र ग्रन्थकारः लिखति नैद्वयं प्रकृतार्थदार्ढ्यबोधनाय। यद्यपि ये न प्राप्ते इत्येव वक्तुं शक्यते। किमर्थमिति चेत् न प्राप्तः न अप्राप्तः नाप्राप्तः इत्युच्यते खलु। तत्र नैद्वयेन पुनः भाव एव बोच्यते। तर्हि ये न प्राप्ते इत्येव वक्तुमुचितं खलु। तथा अकृत्वा नैद्वयम् अत्र योजयित्वा ये न प्राप्ते इति कथनस्य कः आशयः इति चेत् प्रकृतार्थदार्ढ्यबोधनाय। प्रकृतार्थदार्ढ्यबोधनं नाम आवश्यकप्राप्तिः। अतः यत्कर्तृक आवश्यकप्राप्तौ यो विधिः आरभ्यते सः विधिः तस्य बाधकः भवति इति सामान्यतः परिभाषायाः अर्थः फलति। एवं रीत्या अस्य अनया परिभाषया अपवादस्वरूपं बोध्यते। अपवादः अन्येषां शास्त्राणां बाधकः भवति इति बाधकत्वमपि अनया परिभाषया बोध्यते। शास्त्रे उदाहरणानि वयं परिशीलयामश्चेत् कर्मण्यण् इति एकं सूत्रमस्ति। आतोनुपसर्गे कः इति अपरं सूत्रमस्ति। कर्मण्यण् इति सूत्रेण कर्मण्युपपदे धातोः अण् प्रत्ययः कृत् प्रत्ययः विहितः।
यथा कुम्भकारः इत्यत्र कुम्भं करोति इत्यर्थे कर्मणि उपपदे कृञ्धातोः अण् प्रत्यये सति अणः णित्वात् अचो इणिति इत्यनेन वृद्धौ सा च वृद्धिः वरन् रपरः इत्यनेन रपरः भवति। रपरत्वे कुम्भकार इति भवति। कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्यये कुम्भकारः इति रूपं भवति। आदोनुपसर्गे कः इति सूत्रेण कप्रत्ययः उच्यते। अनुपसर्गे सुप्युपपदे आदन्तात् धातोः कप्रत्ययः भवति इति अस्य सूत्रस्य अर्थः। अस्य सूत्रस्य उदाहरणमस्ति गोदः कम्बलदः। गां ददाति इत्यर्थे अनुपसर्गे गाम् इति कर्मणि उपपदे आकारान्त धातुः अस्ति दाधातुः। तस्मात् अनेन सूत्रेण कप्रत्ययः। कप्रत्यये ककारस्य लसक्वदद्धिते इत्यनेन इत्संज्ञा भवति। इत्संज्ञायां लोपे सति आ इति शिष्यते। अयं प्रत्ययः इदानीं कित् भवति। कित्वात् आतो लोपयिति च इत्यनेन आकारलोपे सति गोद इति भवति। कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुपि गोदः इति रूपं भवति। इदानीं कर्मण्यण् इति सूत्रेण गोदः इत्यत्र अण् प्रत्ययः कुतो न इति शङ्का। कारणम् अत्रापि गां ददाति इत्यर्थे गाम् इति कर्म अस्ति, कर्म उपपदमस्ति, धातुः अस्ति। अतः अत्रापि कर्मण्यण् इत्यनेन अण् प्रत्ययः कुतो न भवति इति आशङ्कायाम् इयं परिभाषा एवं बोधयति। येन न अप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति। कर्मण्यण् इति शास्त्रस्य आवश्यकप्राप्तौ आतोनुपसर्गे कः इति शास्त्रम् आरब्धम्। अतः आतोनुपसर्गे कः इति शास्त्रं कर्मण्यण् इति शास्त्रस्य बाधकं भवति। अतः बाधकत्वात् अनुपसर्गे आकारान्त अनुपसर्गे कर्मण्युपपदे आकारान्त धातुभ्यः कप्रत्ययेव न अण् इति बोधयति। अतः गोदः इत्यत्र कप्रत्ययेव भवति न तु अण् प्रत्ययः। एवमेव आद्गुणः इति शास्त्रमस्ति, वृद्धिरेचि इति शास्त्रमस्ति। आद्गुणः इति सूत्रेण अवर्णात् अचिपरे पूर्वपरयोः गुणः एकादेशः भवति इति गुणः विधीयते। यथा रमा ईशः, अत्र अवर्णः अस्ति रमा इत्यत्र मकारोत्तरवर्ती आकारः, तस्य अच् ईशः इत्यत्र ईकारः अस्ति। तस्मिन् परे पूर्वपरयोः स्थाने गुणः नाम आकार ईकारयोः एकारः गुणः भवति। रमेशः इति रूपं भवति। वृद्धिरेचि इति अपरं सूत्रमस्ति। वृद्धिरेचि इति सूत्रेण अवर्णात् एचि परे वृद्धिः एकादेशः भवति इति वृद्धिः एकादेशः विधीयते। कृष्णैकत्वम् इति उदाहरणं। कृष्ण एकत्वम् इति स्थिते इदानीं कृष्ण इत्यत्र नकारोत्तरवर्ती अकारः अच्, तस्य एकत्वम् इत्यत्र एकारे परे इदानीं पूर्वपरयोः स्थाने वृद्धिः, अत्र ऐकारः वृद्धिरादैच् इति आकार ऐकार औकाराणां वृद्धिसंज्ञाविधानात् अत्र ऐकारे सति कृष्णैकत्वम् इति रूपं भवति। इदानीं कृष्ण एकत्वम् इत्यत्र आद्गुणः इत्यनेन गुणः कुतो न भवति। तत्र अवर्णः अस्ति, कृष्ण इत्यत्र नकारोत्तरवर्ती अकारः, तस्य एकत्वम् इत्यत्र एकारः अच् अस्ति। तस्मिन् परे आद्गुणः इत्यनेन गुणः अत्र प्राप्नोत्येव। तर्हि गुणः अत्र कुतः न प्रवर्तते इति चेत् तदानीम् अनया परिभाषया गुणस्य अवश्यप्राप्तौ सति आरभ्यमाना वृद्धिः
अत्र गुणशास्त्रस्य बाधकः भवति। अतः अत्र वृद्धिरेव भवति। यतोहि गुणशास्त्रस्य अप्रवृत्तस्थले वृद्धिशास्त्रस्य चारितार्थ्यं नास्ति। यत्र वृद्धिः प्राप्नोति तत्र सर्वत्र गुणः प्राप्नोत्येव। एवमेव पूर्वमपि यत्र आतोनुपसर्गे कः इच्छनेन कप्रत्ययः प्राप्नोति तत्र सर्वत्र कर्मण्यण् इति सूत्रेण अण् प्रत्ययः प्राप्नोत्येव। एवं सर्वत्रापि यदि अण् प्रत्यये एव भवति चेत् तदानीम् आतोनुपसर्गे कः इति सूत्रं निरवकाशं भवति। एवमेव आद्गुणः इति सूत्रमेव सर्वत्र प्रवर्तते चेत् वृद्धिरेचि इति सूत्रं निरवकाशं भवति। अतः निरवकाशत्वात् अत्र एतानि सूत्राणि अपवादसूत्राणि उत्सर्गसूत्रस्य सूत्राणां बाधकानि भवन्ति इति। अवश्यप्राप्तौ सति आरभ्यमाणं विध्यन्तरम् अवश्यप्राप्तविधिं बाधते इति परिभाषायाः निष्कृष्टः अर्थः इति वक्तुं शक्यते। इदानीं तत्र एकं परिष्कारमपि ग्रन्थकारः परिभाषेन्दुशेखरे अस्माकं कृते बोधयति। एवं विशेषशास्त्रोद्देश्य विशेषधर्मावच्छिन्नवृत्ति सामान्यधर्मावच्छिन्नोद्देश्यकशास्त्रस्य विशेषशास्त्रेण बाधः इति। विशेषशास्त्रोद्देश्य विशेषधर्मावच्छिन्नवृत्ति सामान्यधर्मावच्छिन्नोद्देश्यकशास्त्रस्य विशेषशास्त्रेण बाधः। इदानीं विशेषशास्त्रमस्ति आद्गुणः वृद्धिरेचि इत्यत्र वयं परिशीलयामश्चेत् विशेषशास्त्रमस्ति वृद्धिरेचि इति शास्त्रं। तस्य उद्देश्यं किमस्ति इति चेत् एच् परक अच्त्वम्। एच् परक अच्त्वं तस्य उद्देश्यमस्ति। तद्वृत्ति विशेषधर्मावच्छिन्नं नाम तद्वृत्ति विशेषधर्मावच्छिन्नं तत्र एच् परक अच्त्वं। तद्वृत्ति सामान्यधर्मम् अच् परक अकारः अच् परक अत्वम् इति। तादृशस्य धर्मावच्छिन्नस्य उद्देश्यकशास्त्रस्य विशेषशास्त्रेण बाधः। अतः यदि अवर्णात् अच् एज् भिन्न अचिपरे अवर्णात् एज् भिन्न अचिपरे वृद्धिः भवति। अवर्णात् एज् भिन्न अचि गुणः भवति। एचि वृद्धिः इति निर्णयः कर्तव्यः। अवर्णात् एज् भिन्न अचि गुणः एचि वृद्धिः इति निर्णयः स्वीकर्तव्यः। एवमेव कर्मण्यण् आतोनुपसर्गे कः इति द्वयोः शास्त्रयोः विषयेपि एवमेव धातुभिन्न उपसर्ग अनुपसर्गे अण् प्रत्ययः। आकारान्त धातुभिन्न अनुपसर्गे अण् प्रत्ययः। आकारान्त धातुस्थले तु कप्रत्ययेव इति द्वयोः शास्त्रयोः तत्र पृथक् पृथक् व्यवस्था कर्तव्या इति। उत्सर्गशास्त्र उद्देश्ये अपवादशास्त्रस्य प्रवृत्तियोग्यलक्ष्यातिरिक्तत्वेन संकोचः पूर्वोक्तरीत्या कर्तव्यः। अतः कर्मण्युपपदे अनुपसर्गक आदन्तेतरधातोः अण् भवति। तद्भिन्नेभ्यः एतेभ्य एव अण् भवति। एतद् भिन्नः कप्रत्ययस्य विषयः भवति। तच्च शास्त्रम् अपवादशास्त्रं भवति। ततः परम् अन्योपि कश्चित् विचारः ग्रन्थकारेण अत्र प्रस्तुतः। तदप्राप्तियोग्ये अचारितार्ध्यं बाधकत्वे बीजम् इति। तदप्राप्तियोग्ये उत्सर्गशास्त्र अप्राप्तियोग्यस्थले अपवादशास्त्रस्य चारितार्थ्यं नास्ति। पूर्वमेव उक्तं यत्र वृद्धिः प्राप्नोति तत्र सर्वत्र गुणः प्राप्नोत्येव। एवं यत्र कप्रत्ययः प्राप्नोति तत्र सर्वत्र अण् प्रत्ययः प्राप्नोत्येव। अतः
तदप्राप्तियोग्ये उत्सर्गशास्त्र अप्राप्तियोग्यस्थले अचारितार्ज्यम् अपवादशास्त्रस्य यस्य शास्त्रस्य चारितार्ज्यं नास्ति तच्च शास्त्रम् अपवादशास्त्रं भवति। अतः प्रथमतः अपवादशास्त्रस्य अवकाशं कल्पयित्वा तद्भिन्नस्थले एव उत्सर्गशास्त्रस्य प्रवृत्तिः वक्तव्या इति। इतः परं कश्चन विशिष्टः अपि विचारः अत्र प्रस्तूयते। कदाचित् किं भवति, उत्सर्गशास्त्रम् अस्ति, उत्सर्गशास्त्रमस्ति, अपवादशास्त्रमस्ति। उत्सर्गशास्त्रप्रवृत्त्युत्तरं तत्पूर्वकालं समकालं वा यत्र अपवादस्य प्राप्तिः तत्रापि बाधकत्वं स्वीक्रियते। उत्सर्गशास्त्रप्रवृत्ति अनन्तरम् अथवा उत्सर्गशास्त्रतः पूर्वकालं समकालं वा यत्र अपवादस्य प्राप्तिः भवति तत्रापि बाधकत्वं स्वीक्रियते। यथा सर्वेषाम् इति रूपविषये वयं परिशीलयामश्चेत् अत्र एवमस्ति स्थितिः। सर्वशब्दः सर्वादिगणे पठितः, अतः सर्वशब्दस्य सर्वादीनि सर्वनामानि इत्यनेन सर्वनामसंज्ञा भवति। तस्मात् षष्ठी बहुवचने आं प्रत्यये सर्वा आम् इति स्थिते आमि सर्वनाम्नः सुटु इत्यनेन आमः षडागमः, षडागमः सुट्टु टित्तु, टित्वात् आद्यवयोत्वेन आगच्छति। तत्र मकारस्य इत्संज्ञा उकारस्यापि उपदेशे जनुनासिके इति इत्यनेन इत्संज्ञा। तदानीं सर्वा स आं सां सर्वा साम् इति स्थिते इदानीं बहुवचने झल्येत् इत्यनेन येत्वे सर्वे साम् आदेशप्रत्ययोः इत्यनेन षत्वे सर्वेषाम् इति रूपं भवति। अत्र सर्वा आम् इत्यवस्थायाम् आमि सर्वनाम्नः सुटु इत्यनेन सुडागमः प्राप्नोति, ह्रस्वनद्यापोनुटु इत्यनेन नुडागमः प्राप्नोति। अदन्तात् सर्वनाम्नः परस्य आमः सुडागमः स्यात् इति सुडागमः प्राप्नोति, ह्रस्वान्तात् नद्यन्तादावन्ताच्च परस्य आमः नुडागमः स्यात् इत्यनेन नुडागमः प्राप्नोति। इदानीं नुडागमः कर्तव्यो वा सुडागमः कर्तव्यो वा इति चेत् नुडागमः सर्वत्र भवति। ह्रस्वान्तात् नद्यन्तात् आबन्ताच्च परस्यामः नुडागमः भवति। अतः एतद् उत्सर्गशास्त्रं भवति। सर्वादीनि सर्वनाम संज्ञा येषां भवति, अदन्तसर्वनाम अस्ति चेत् तदानीम् आमि सर्वनाम्नः सुटु इत्यनेन सुडागमः भवति इति विशिष्य बोच्यते। सुडागमः विशिष्य उक्तः। अतः सुडागमः अपवादशास्त्रं भवति। अपवादत्वात् तत्र सुडागमः कृतः। सुडागम अनन्तरम् इदानीं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषया इदानीं सुड्विशिष्टस्यापि आम्त्वेन ग्रहणे अत्र इदानीं सुडागमः इदानीं पुनः नुडागमः प्राप्नोति। तथापि न क्रियते, तथापि अत्र न क्रियते। तत्र कारणं किम् इति चेत् अस्माभिः अपवादस्य बाधकत्वे लौकिकन्यायः स्वीकृतः। कोऽसौ लौकिकन्यायः इति किञ्चित् परिशीलयामश्चेत् ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय इति लौकिकः न्यायः अस्ति। कौण्डिन्यः अपि ब्राह्मण एव, अतः ब्राह्मणेभ्यो दधि दीयताम् इति कथनेन कौण्डिन्याय अपि दधिदानं प्रसक्तं। परं विशिष्य तक्रं कौण्डिन्याय इति कथनात् कौण्डिन्याय तक्रमेव दीयते। यद्यपि तक्रदानात् पूर्वं वा तक्रदान अनन्तरं वा दधि दातुं शक्यते,
तथा प्राप्तिः अस्ति तथापि न क्रियते। तद्वत् अत्रापि लौकिकन्यायेन बाधकत्वे सति अपवादशास्त्रप्रवृत्ति अनन्तरम् उत्सर्गशास्त्रस्य प्राप्तिः अस्ति चेदपि उत्सर्गशास्त्रं न प्रवर्तते इत्येव अत्र भाष्यकारादीनाम् आशयः। अतः सर्वेषाम् इत्यत्र षुडनन्तरं नुटः प्राप्तिः अस्ति चेदपि न क्रियते। प्रथमद्विर्वचनस्य तदुत्तरं सावकाशेनापि द्वितीयद्विर्वचनेन बाधः इति परिभाषेन्द्रशेखरे अस्यां परिभाषायां पंक्तिः अस्ति। अस्याः पंक्तेः अयमाशयः ऊर्नुनाव इति ऊर्णै आच्छादने इति धातोः लिट् कर्तरि लिट् लकारे प्रथमपुरुष एकवचनं भवति ऊर्नुनाव इति। तत्र ऊर्णै इति धातुः तस्मात् लिट् लिटः स्थाने तिप्पु तिपः स्थाने नलादेशः। नलादेशे ऊर्नु आ इति स्थिते इदानीं वस्तुतः रूपं कथं भवति इति प्रथमतः उक्त्वा तदनन्तरम् अनुपपत्तिः प्रदर्श्यते। ऊर्नु आ इत्यवस्थायाम् इदानीं लिटिधातोरणभ्यासस्य इच्छनेन द्वित्वं कस्य भवति इति चेत् अजादेर्द्वितीयस्य इच्छनेन द्वितीयवर्णस्य प्राप्नोति। द्वितीयवर्णः इति चेत् ऋनु इति भवति। तत्र नन्द्रासंयोगादयः इति निषेधात् रेफस्य न भवति, नत्वस्य असिद्धत्वात् नुशब्दस्य द्वित्वं भवति नु इति। तदानीम् ऊर्नुनु आ इदानीम् अचोयणिति इच्छनेन वृद्धौ ऊर्नुनौ आ आवादेशे ऊर्नुनाव इति रूपं भवति। ऊर्णै धातुः वस्तुतः इजादिः अस्ति, गुरुमत् अस्ति। अतः लिटि इजादेश्च गुरुमतो नृच्छः इच्छनेन आं प्राप्नोति। प्राप्ते ऊर्णोतेराम्नेति वाच्यम् इति वार्तिककारेण ऊर्णै धातोः आं न भवति इति कथनात् अत्र आं न भवति ऊर्नुनाव इति रूपं भवति। इदानीम् अत्र द्वित्वम् एकाचो द्वे प्रथमस्य इच्छनेन ऊर् इत्यस्य अजादेर्द्वितीयस्य इच्छनेन नु इत्यस्यापि कर्तुं शक्यते। तथापि अत्र येरणाप्राप्तिन्यायेन बाधकत्वस्वीकारात् अत्र पुनः द्वित्वं न क्रियते इति। एवमेव उत्थानम् इत्यादि स्थलेषु उदु स्थानम् इति स्थिते उदस्तास्तंभोः पूर्वस्य इत्यनेन पूर्वसवर्णः उक्तः। स च पूर्वसवर्णः कस्य भवति इति चेत् आदेः परस्य इत्यनेन परस्य द्विहितं कार्यं तत्तस्य आदेः बोध्यम् इत्यनेन आदेः भवति पूर्वसवर्णः भवति। उत्थानं सकारस्य पूर्वसवर्णे सति उत्थानम् इति रूपं सिद्ध्यति। अत्र आदेः परस्य इच्छनेन इति परिभाषया अकारस्य सकारस्य प्राप्नोति। अलोन्त्यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलादेशः स्यात् इच्छनेन उद् इति दकारस्य प्राप्नोति। इदानीं आदेः परस्य इत्यस्य प्रवृत्ति इत्यनेन आदौ कर्तुं शक्यते, अलोन्त्यस्य इत्यनेन अन्त्यस्यापि कर्तुं शक्यते। तथापि अलोन्त्यस्य आदेः परस्य इत्यनयोः मध्ये सावकाशत्वेपि बाधः स्वीक्रियते। अतः अलोन्त्यस्य इत्यनन्तरम् आदेः परस्य इत्यस्य प्राप्तिः अस्ति, तथापि बाधकत्वं स्वीकृतम्। अत्र मिदचोन्त्यात् परः इति सूत्रभाष्यम् अस्माभिः किञ्चित् परिशीलनीयम्। तत्र भाष्यकारः एवम् उक्तवान्, नैव ईश्वरः आज्ञापयति नापि धर्मसूत्रकाराः पठन्ति
अपवादैः उत्सर्गाः बाध्यन्तामिति किं तर्हि लौकिकोऽयं दृष्टान्तः लोके हि सत्यपि संभवे बाधनं भवति तद्यथा दधि ब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय इति। तत्र अपवादशास्त्रेण उत्सर्गशास्त्रस्य बाधः वक्तव्यः इति चेत् ईश्वराज्ञा नापेक्षिता भो। धर्मसूत्रकारापि न पठन्ति। किं तर्हि लौकिकोऽयं दृष्टान्तः। अस्माकं शास्त्रस्य लोकेन साकं महान् सम्बन्धः अस्ति। अतः लौकिकः दृष्टान्तः अस्ति भो। सत्यपि संभवे बाधनं भवति। यथा ब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय इत्यत्र कौण्डिन्याय तक्रदान अनन्तरम् अपि दधिदानस्य प्राप्तिः अस्ति, तथापि बाधनं भवत्येव इति भाष्यकारेण स्पष्टमुक्तम्। अतः अपवादशास्त्र अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः भवतु, तथापि तत् न प्रवर्तते इति भाष्यकारस्य आशयः। अनवकाशाः आयादयः इति कश्चित् विचारः अत्र ग्रन्थकर्त्रा प्रदर्शितं। स च विचारः एवं वर्तते। आयादय आर्धधातुके वा इति सूत्रेण आर्धधातुकलकारेषु आयादयः विकल्पेन भवन्ति। गुपू धूप विच्छि पणिपणिभ्य आयः इति सूत्रेण आयप्रत्ययः विहितः। अयञ्च आयप्रत्ययः सनादिषु एकः प्रत्ययः। सन् क्यच् काम्यच् क्यङ् क्यश् आचार क्विप् णिच् यङ् यक् आय इयङ् णिङ् एते 12 प्रत्ययाः सनादिप्रत्ययाः सनादयः इति व्यवहारः। तत्र आयप्रत्ययः गुपूधूपविच्छिपणिपणिभ्यः विहितः गोपायति इत्यादि रूपाणि भवन्ति। तत्र आर्धधातुकलकारेषु आयादयः विकल्पेन भवन्ति इति तेन सूत्रेण बोध्यते। तस्मिन् सूत्रे भाष्ये एवं विचारः प्रस्तुतः अस्ति। उत्सर्गशास्त्रप्रवृत्तिकालिकलक्ष्यशून्यत्वलक्षणम् अनवकाशत्वम् उभयसाधारणं बाधकता बीजम्। उत्सर्गशास्त्रप्रवृत्तिकालिकलक्ष्यशून्यत्वं नाम उत्सर्गशास्त्रस्य अप्राप्तिस्थले कुत्रापि यस्य शास्त्रस्य चारितार्ज्यं प्रदर्शयितुं वयं न शक्नुमः, तादृशं शास्त्रम् अपवादशास्त्रं भवति। तदेव अनवकाशत्वम्। एतद् उभयसाधारणं बाधकता बीजम्। तत्र हि भाष्ये एवं विचारः प्रस्तुतः। स्यादिवलीयस्त्वन्तु विप्रतिषेधेन तुल्यनिमित्तत्वात्। स्यादिभिस्तु आयादीनां बाधनं प्राप्नोति। किं कारणं? विप्रतिषेधेन तुल्यनिमित्तत्वात्। तुल्यं वा निमित्तम् आयादीनां स्यादीनाञ्च। स्यादीनाम् अवकाशः करिष्यति हरिष्यति। आयादीनाम् अवकाशः गोपायति धूपायति इति। इह उभयं प्राप्नोति। गोपायिष्यति धूपायिष्यति। अत्र आयादीन् बाधित्वा परत्वात् स्यादयः प्राप्नुवन्ति इत्याशङ्क्य अनवकाशाः आयादयः इति भाष्यकारेण उक्तम्। स्यादि अप्राप्तियोग्ये लिटि यतोहि स्यादीनां तत्र प्राप्तिः नास्ति। लिट्लकारे स्यादीनां प्राप्तिः नास्ति। तत्र एवं आशीर्लिङ्लकारे यतोहि आर्धधातुकेष्वेव खलु विकल्पः, अतः आशीर्लिङ्लकारे च तत्सूत्रविहितानाम् आयादीनां चारितार्थ्यमस्ति। आयादयार्धात् वा इति सूत्रविहित आयादीनां चारितार्थ्यम् अस्ति। एवञ्च शपि कृते चरितार्थानामपि आयादीनाम् अनवकाशत्वप्रतिपादनपरेण अनेन भाष्येण
ఉత్సర్గశాస్త్ర ప్రవృత్తికాలిక లక్ష్యశూన్యత్వలక్షణం అనవకాశత్వం ఏతద్ ఉభయసాధారణం బాధకతా బీజం ఇది భాష్యకారణం ఆశయः. అతః అనవకాశత్వం నామ ఏతాదృశం ఇది భాష్యకారణం ఆశయः. ఇతః పరం కశ్చిద్ విశిష్టः విచారः వర్తతే. విషయభేదే అపవాదత్వం వర్తతే నవా ఇది. విషయభేదే అపవాదత్వం వర్తతే ఇది గ్రంథకారः అభిప్రైతి. అత్ర చ ప్రమాణమపి ప్రదర్శయతి. నతిసృచతశ్రు ఇది సూత్రం. నతిసృచతశ్రు ఇది సూత్రేణ తిస్రు చతస్రు ఏతయోః నామి దీర్ఘో న స్యాత్ ఇది దీర్ఘः నిషిధ్యతే. దీర్ఘనిషేధ విధాయకం సూత్రం. తత్ర తిసృణాం ఇది ఉదాహరణం. ఇదానీం తద్ పరిశీలయామः. త్రిశబ్దస్య స్త్రీలింగే షష్ఠీ బహువచనే ఆం ప్రత్యయः ఆం ప్రత్యయే త్రి ఆం ఇది స్థితే త్రిచతురో స్త్రియాం తిసృచతస్రు ఇచ్చనేన త్రిశబ్దస్య తిస్రాదేశः. తిస్రాదేశే తిసృ ఆం ఇది స్థితే అచిరరుతః ఇచ్చనేన అజాదౌ ప్రత్యయే పరే ऋकारस्य रेफादेशः विहितः. तदानीं तिसृ आम् इति जाते. इदानीं वस्तुतः अचिररुतः इति रेफादेशः प्रथमं न कर्तव्यः. रूपं तिसृ आम् इति स्थिते इदानीं नामीचनेन दीर्घे प्राप्ते दीर्घवारणार्थं न तिसृचतस्रु इचनेन इति सूत्रं कृतम्. अतः दीर्घः न भवति. तदनन्तरं रुवर्णान्नस्यणत्वं वाच्यम् इचनेन ह्रस्वनज्जापोनुटु इचनेन नुडागमे रुवर्णान्नस्यणत्वं वाच्यम् इचनेन णत्वे तिसृणाम् इति रूपं भवति. अत्र तिसृ आम् इत्यवस्थायाम् अचिररुतः इचनेन रेफादेशः प्राप्नोति. ह्रस्वनज्जापोनुटु इचनेन नुडागमः प्राप्नोति. नुडागमः सर्वत्र भवति. ह्रस्वान्तात् नद्यन्तात् आबन्ताच्च परस्य आमः नुडागमः स्यात् इति कथनात् नुडागमशास्त्रम् उत्सर्गशास्त्रं भवति. अतः उत्सर्गशास्त्रं नुडागमशास्त्रं बाधित्वा अपवादत्वात् रादेशे प्राप्ते तदानीम् एकं वचनमेकम् आरब्धं. नुमचिरतृज्वद्भावगुणेभ्यो नुट् पूर्वप्रतिषेधेन इच वचनेन नुडागमे तिसृ नाम इति जाते नामीचनेन दीर्घे प्राप्ते तद्वारणार्थं न तिसृचतस्रु इति निषेधः इति. अत्र रादेशः प्रकृतेः विधीयते. तिस्रि इति ऋकारस्य रादेशः विधीयते. नुडागमः आं प्रत्ययस्य विधीयते. एवं विषयभेदः वर्तते. तथापि अपवादत्वं स्वीकृतम्. अतः विषयभेदे अपवादत्वम् अङ्गीक्रियते इति ग्रन्थकर्तुः आशयः. अन्यथा अत्र नुटं बाधित्वा परत्वात् रादेशे सति तिसृ आम् इति जाते इदानीं नुटः प्राप्तिः नास्ति खलु. नुटः अप्राप्य तिसृचतस्रोः नामपरत्वस्यैव अभावेन दीर्घस्य प्राप्तेरेव अभावे नामिपरे तिसृचतस्रोः दीर्घनिषेधविधानं व्यर्थं. तद्व्यर्थीभूय अत्र विषयभेदेपि अपवादत्वं वर्तते इति ज्ञापयति. अत्र भाष्यकारस्य वचनमप्यस्ति. न रादेशो नुटं बाधते इति यदयं न तिसृचतस्रु इति प्रतिषेधं शास्ति नामि दीर्घत्वस्य इति.
अतः विषयभेदेपि बाधकत्वम् अपवादत्वम् अस्ति। विषयभेदे बाध्यबाधकभाव अनङ्गीकारे तयोः बाध्यबाधकशङ्कां कृत्वा नतिसृजतश्री इति ज्ञापकेन तद्वारणं भाष्यकाराणां सुतराम् असङ्गतं स्यात्। अतः अनेन ज्ञायते विषयभेदे पि अपवादत्वं वर्तते एव इति। अत्र केचन एवं वदन्ति अनेनैव निषेधेन नाम नतिसृजतश्री इति निषेधेनैव विषयभेदे अपवादत्व अभावः बोध्यते इति। तेषामयम् आशयः। तिसृ आम् इति स्थिते अचिरऋतः इत्यनेन रादेशः प्राप्नोति, ह्रस्वनज्जा पोरुटु इत्यनेन नुडागमश्च प्राप्नोति इति तैरप्युक्तम् एतैरपि उच्यते। इदानीं विषयभेदेपि बाध्यबाधकभावस्वीकारे अपवादत्वात् अत्र रादेशे तिसृ आम् इति भवति। तथा चेत् इदानीं नुटः प्राप्तिरेव नास्ति खलु, नुटः अप्राप्त्य तिसृचतुस्रोः नाम्परत्व असम्भवेन दीर्घस्य प्राप्तेरेव अभावेन नामिपरेतयोः दीर्घनिषेधविधानं व्यर्थम् इति उक्त्वा तद्व्यर्थीभूय विषयभेदे न बाध्यबाधकभावः इति ज्ञापयति। अतः रादेशनुटोः न बाध्यबाधकभावः। अतः पूर्वन्नुटि नाम्परकत्वात् इदानीं दीर्घे प्राप्ते तद्वारणाय नतिसृजतश्रु इति सूत्रं स्वांसे चरितार्थं भवति इति ते वदन्ति। अतः इदानीं नतिसृजतश्रु इति निषेधमेव विषयभेदे अपवादत्वम् अस्ति इति बोधयति इति ग्रन्थकृत् वदति। विषयभेदे अपवादत्व अभावं बोधयति इति अन्ये वदन्ति। इदानीं कथं निर्णयः कर्तव्यः इति सङ्कटस्थितिः उत्पन्ना। परं ग्रन्थकारः वदति विषयभेदेपि अपवादत्वं भाष्याभिमतमस्ति इति। कथम् इति चेत् स्रजिष्ठः इति रूपविषये तत्र भाष्यकारेण विषयभेदेपि अपवादत्वम् अस्ति इति स्वाभिप्रायः प्रकटितः इति। स्रजिष्ठः इति रूपं कथं भवति इति चेत् अतिशयेन स्रग्वी स्रजिष्ठः इति। स्रज शब्दस्य अस्मायामेदास्रजो विनिः इत्यनेन विनिप्रत्ययः, विनिप्रत्यये स्रग्विन् इति भवति, स्रग्वी इति तस्य रूपं भवति। इदानीं स्रग्विन् इत्यस्मात् अतिसायने तमविष्टनौ इत्यनेन इष्टन् प्रत्ययः, इष्टन् प्रत्यये स्रग्विन् इष्ट इति स्थिते इदानीम् अत्र इष्टन् प्रत्ययः अजादिप्रत्ययः, अजादिप्रत्ययपरकत्वात् अत्र इदानीं भसंज्ञा अस्ति, स्रग्विन् इति नान्तमस्ति। अतः नस्तद्धिते नान्तस्य भस्यटेर्लोपस्यात् तद्धिते इत्यनेन टिलोपः प्राप्नोति। विन्मतोर्लुकु इत्यनेन विन्मतुपु एतयोः लुक् भवति इति विनः लुक् प्राप्नोति। अत्र विन्मतोर्लुकु इति लुकु विशिष्य विनः विधानात् नस्तद्धिते इति टिलोपस्य विनः विन्मतोर्लुकु अपवादः भवति। अपवादत्वात् अत्र विनः लुक् भवति। लुकि सति स्रज् इष्ट स्रजिष्ट स्रजिष्ठः इति रूपं भवति। इदानीम् अत्र स्रज् इष्ट इति स्थिते इदानीम् अत्र पुनः टेः इत्यनेन टिलोपः प्राप्नोति। टेः इत्यनेन इदानीमपि भसंज्ञा अस्ति,
भसंज्ञायाः सत्वात् टेः इत्यनेन स्रज् इत्यत्र अज् टी भवति, तस्य लोपः प्राप्नोति इति आशङ्क्य विन्मतोर्लुकु टिलोपसामान्यस्य बाधकः भवति इत्युक्तम्। विन्मतोर्लुकु इत्यनेन विहितः लुक् टिलोपसामान्यस्य बाधकः भवति इति भाष्यकारेण उक्तम्। अत्र किञ्चित् परिशीलयामश्चेत् विन्मतोर्लुकु इत्यनेन लुक् कस्य? विन् इत्यस्य। प्रथमटिलोपः नाम स्रग्विन् इष्ट इत्यवस्थायां नस्तद्धिते इत्यनेन क्रियमाणः टिलोपः कस्य? इन् इत्यस्य। अनन्तरं टेः इत्यनेन टिलोपः कस्य? अज् इत्यस्य। तर्हि विषयभेदः अत्र विन् इत्यस्य, इन् इत्यस्य, अज् इत्यस्य महान्तः विषयभेदाः सन्ति खलु। तथापि अत्र बाध्यबाधकभावः भाष्यकारेण स्वीकृतः। अतः विषयभेदेपि अपवादत्वं भाष्यकारसम्मतमस्ति। अतः विषयभेदे अपवादत्वमस्ति इत्यत्रैव नतिस्रजतस्रु इति निषेधः ज्ञापकं भवति इति ग्रन्थकर्ता अभिप्रैति। तदनन्तरम् अत्र किञ्चित् कैयटस्य कश्चित् विचारः अस्ति, तदिदानीम् अत्र उपस्थाप्यते। दयतेर्दिगिलिटि इति एकं सूत्रमस्ति। तेन सूत्रेण देङ् धातोः लिटि दिग्यादेशः उक्तः। दिग्यादेशः उक्तः। देङ् धातोः कर्तरि लिटि प्रथमपुरुष एकवचने आत्मनेपदे तिप्तस्जि इत्यादिना तप्रत्यये दे त इति स्थिते इदानीम् अत्र दयतेर्दिगिलिटि इत्यनेन दिग्यादेशः, तदनन्तरं लिटश्चदयोरे सिरेच् इत्यनेन ता इत्यस्य एषादेशे सति दिग्ये इति रूपं भवति। इदानीम् अत्र दे ता इत्यवस्थायां लिटिधातोरणभ्यासस्य इत्यनेन द्वित्वं प्राप्नोति, दयतेर्दिगिलिटि इत्यनेन दिग्यादेशश्च प्राप्नोति। तदानीं द्वित्वं बाधित्वा अपवादत्वात् दिग्यादेशः भवति। अतः दिग्ये इति रूपं भवति इति। अत्र द्वित्वोत्तरं दिग्यादेशस्य चारितार्थ्यं कैयटेन इत्थम् एवमुक्तं। ननु अवश्यम् अनवकाशेन बाधकेन भाव्यं नैवायमनवकाशः कृतेपि द्विर्वचने प्रवृत्त्यविघाताद् इति। अस्य अयमाशयः द्वित्वोत्तरं चरितार्थस्य दिग्यादेशस्य द्वित्वबाधकत्वं नोपपद्यते इति कैयटस्य आशयः। परन्तु अत्र कैयटाशयः अयुक्तः इति ग्रन्थकारः वदति। कारणं सत्यपिशम्भवे तदप्राप्तिविषये चारितार्थ्याभावमात्रेण बाधकतायाः भाष्यकृता तत्र तत्र उक्तत्वात्। सत्यपिशम्भवे तदप्राप्तिविषये चारितार्थ्य अभावमात्रेण बाधकतायाः भाष्यकृता बहुषु स्थलेषु उक्तत्वात्। अतः कैयटोक्तं व्याख्यानम् अयुक्तम्। कैयटस्यैव उत्तर स्वग्रन्थविरोधः अत्र इदानीं व्याख्यातृभिः प्रदर्शितं। तत्र कैयटः एवम् अनन्तरभाष्यव्याख्यानसन्दर्भे लिखितवान्। अथ पुनरेवमप्यनवकाशं मन्यसे तदा लक्ष्यदोषप्रसङ्गः बभूव इति तदुत्तरग्रन्थेन पूर्वग्रन्थः स्व अनभिमतः इति निश्चीयते। तत्र केवलं भाष्यव्याख्यानसन्दर्भे तथा लिखितवान्, परन्तु तस्य आशयस्तु एवम् अस्ति इति ग्रन्थकारः वदति। अतः कैयटग्रन्थः पूर्वोक्तकैयटग्रन्थः उत्तरकैयटग्रन्थेन विरोधात् अयुक्तः इति ग्रन्थकारः अभिप्रैति। इदानीं बाधकत्वविषये निष्कर्षः क्रियते। अत्र
असंभव एव बाधकत्वं विरोधस्य तद्बीजत्वात् इति वार्तिककारमतम्। असंभवे एव बाधकत्वं भवति इति असंभवे एव बाधकत्वं विरोधः विरोधस्य तद्बीजत्वात् इति वार्तिककारमतं। सत्यपि संभवे बाधनं भवति इति भाष्यकारस्य आशयः। वार्तिककाररीत्या दिग्यादेशेन द्वित्वबाधनं वक्तुं न शक्यं। कारणं तदुत्तरमपि दिग्यादेश उत्तरमपि द्वित्वस्य प्राप्तेः। दिग्यादेश उत्तरमपि द्वित्वस्य प्राप्तिः अस्ति। अतः वार्तिककारमतं लक्ष्यशुद्ध्युपयोगी न भवति इति भाष्यकारेण त्यक्तम्। उक्तं कि मृत्योन्त्यात् परः इति सूत्रे भाष्यकारेण नैव ईश्वरः आज्ञापयति नापि धर्मसूत्रकाराः पठन्ति अपवादैः उत्सर्गाः बाध्यन्तामिति। किं तर्हि लौकिकोऽयं दृष्टान्तः लोके हि सत्यपि संभवे बाधनं भवति तद्यथा ब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय इति। तक्रकौण्डिन्यन्यायमूलकः बाधः निरवकाशित्वेन बाधश्च उभावपि बाधौ येन नाप्राप्तन्याये बाधे एव अंतर्भवतः। अतः उभयोरपि समानविषयत्वं विद्यते। तक्रकौण्डिन्यन्यायः इयं परिभाषा च विधेयविषये एव तदप्राप्तियोग्य आचारितार्थ्यविषये एव इति ग्रन्थकर्तुः आशयः।